नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः भ्वादिप्रकरण पाठे भवतां समेषां स्वागतम् अस्ति। विगते पाठे तिप्री तेप्री ष्टिप्री स्टेप्री क्षरणार्थाः इत्येतावत् पर्यन्तं धातूनां रूपाणि निगदितानि। तेप्री कंपने इति च। ततः अग्रे ग्लेप्री दैन्ये इत्यारभ्य अद्य यथाशक्यं धातूनां रूपाणि वक्तुं प्रयत्यते। ग्लेप्री दैन्ये वर्तते। ऋदित् धातुः अस्ति। ग्लेप धातुः दीनतायाम् अर्थे वर्तते। दीनता प्रदर्शने व्यापारे। लटि ग्लेपते ग्लेपेते ग्लेपन्ते ग्लेपसे ग्लेपेते ग्लेपद्वे ग्लेपे ग्लेपावहे ग्लेपामहे। लिटि ग्लेप इत्यस्य द्वित्वे पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे हलादिशेषे ह्रस्वः इति सूत्रेण अभ्यासे एकारस्य ह्रस्वे इकारे एच इक् ह्रस्वादेशे इति उक्तरीत्या एचः स्थाने क्रियमाणः ह्रस्वः इग् भवति। एकारस्य इकारः इकारस्य इकारः ओकार उकारयोः उकारः। एकारस्य ह्रस्वे इकारे गकारस्य कुहोश्चुः इति चित्वे जकारे तस्य अभ्यासे चर्च इति जस्त्वे जकारे जिग्लेपे इति रूपम्। जिग्लेपे जिग्लेपाते जिग्लेपिरे जिग्लेपिषे जिग्लेपाते जिग्लेपिद्वे जिग्लेपे जिग्लेपिवहे जिग्लेपिमहे। लुटि ग्लेपिता ग्लेपितारौ ग्लेपितारः ग्लेपितासे ग्लेपितासाते ग्लेपिताद्वे ग्लेपिताहे ग्लेपितास्वहे ग्लेपितास्महे। लृटि ग्लेपिष्यते ग्लेपिष्येते ग्लेपिष्यन्ते ग्लेपिष्यसे ग्लेपिष्येते ग्लेपिष्यद्वे ग्लेपिष्ये ग्लेपिष्यावहे ग्लेपिष्यामहे। लोटि ग्लेपतां ग्लेपेतां ग्लेपन्तां ग्लेपस्व ग्लेपेतां ग्लेपत्वं ग्लेपै ग्लेपावहै ग्लेपामहे। लङि अग्लप अग्लेपत अग्लेपेताम अग्लेपन्त अग्लेपथाः अग्लेपेताम अग्लेपत्वम अग्लेपे अग्लेपावहि अग्लेपामहि। लिङि ग्लेपेत ग्लेपेयाताम ग्लेपेरन् ग्लेपेथाः ग्लेपेयाताम ग्लेपेत्वम ग्लेपेय ग्लेपेवहि ग्लेपेमहि। आशीर्लिङि ग्लेपिशिष्ट ग्लेपिशीयास्तां ग्लेपिशीरन् ग्लेपिशिष्ठाः ग्लेपिशीयास्थां ग्लेपिशीत्वं ग्लेपिशीय ग्लेपिशीवहि ग्लेपिशीमहि। लुङि अग्लेपिष्ट अग्लेपिशाताम् अग्लेपिशत अग्लेपिष्ठाः अग्लेपिशाताम् अग्लेपित्वम् अग्लेपिध्वम् अग्लेपिषि अग्लेपिष्वहि अग्लेपिष्महि। लृङि अग्लेपिष्यत अग्लेपिष्येताम् अग्लेपिष्यन्त अग्लेपिष्यथाः अग्लेपिष्येताम् अग्लेपिष्यत्वम् अग्लेपिष्ये अग्लेपिष्यावहि अग्लेपिष्यामहि। अग्रे अस्ति टु वेप्रि कंपनो। अयं धातुः ट्वित् वर्तते। आदिरीन् टुडवः इति सूत्रेण आदे टु शब्दस्य वित्संज्ञा भवति। ट्वितः फलं भवति। ट्वितो थुच् इति सूत्रेण अथुच् प्रत्ययः। वेप धातोः अथुचि प्रत्यये वेपथुः इति रूपं भवति। श्रीमद्भगवद्गीतायां वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं
स्रंसते हस्तात् स्वच्चैव परिदह्यते। तत्र वेपथुः इति प्रयोगः अस्ति। अस्मादेव वेप धातोः अथुचि प्रत्यये प्रातिपदिकत्वात् सौ वेपथुः इति रूपम्। अस्य लट् लकारे वेपते वेपेते वेपन्ते वेपसे वेपेथे वेपद्वे वेपे वेपावहे वेपामहे। लिटि लकारे विवेपे विवेपाते विवेपिरे विवेपिषे विवेपाथे विवेपिद्वे विवेपे विवेपिवहे विवेपिमहे। लुटि लकारे वेपिता वेपितारौ वेपितारः वेपितासे वेपितासाथे वेपिताद्वे वेपिताहे वेपितास्महे वेपितास्महे। लिटि वेपिष्यते वेपिष्यते वेपिष्यन्ते वेपिष्यसे वेपिष्येते वेपिष्यद्वे वेपिष्ये वेपिष्यावहे वेपिष्यामहे। लोटि वेपतां वेपेतां वेपन्तां वेपस्व वेपेतां वेपत्वं वेपै वेपावहै वेपामहे। लङि अवेपत अवेपेताम् अवेपन्त अवेपथाः अवेपेताम् अवेपत्वम् अवेपे अवेपावहि अवेपामहि। विधिलिंगी वेपेत वेपेयातां वेपेरन् वेपेथाः वेपेयाथां वेपेत्वम् वेपेय वेपेवहि वेपेमहि। आशीर्लिंगी वेपिशिष्ट वेपिशीयास्तां वेपिशीरन् वेपिशिष्ठाः वेपिशीयास्तां वेपिशीत्वं वेपिशीय वेपिशीवहि वेपिशीमहि। लुङि अवेपिष्ट अवेपिशाताम् अवेपिशत अवेपिष्ठाः अवेपिशाताम् अवेपित्वम् अवेपित्वम् अवेपिषि अवेपिष्वहि अवेपिष्महि। दृङि अवेपिष्यत अवेपिष्येताम् अवेपिष्यन्त अवेपिष्यथाः अवेपिष्येताम् अवेपिष्यत्वम् अवेपिष्ये अवेपिष्यावहि अवेपिष्यामहि। केप्री गेप्री ग्लेप्री च एते त्रयः धातवः अपि वर्तन्ते। कस्मिन् अर्थे? च शब्देन कंपने अर्थे। किंच अग्रे कथ्यमानः यः अर्थः मेप्री रेप्री लेप्री गतौ इति तस्मिन्नपि अर्थे गतौ अपि अर्थे ग्रंथकारो ब्रवीति चात् कंपने गतौ च। केप्री गेप्री ग्लेप्री च इत्यत्र च शब्देन पूर्वोक्तः अर्थः अपि गृह्यते परोक्तः अर्थः अपि गृह्यते। अन्यथा यदि पूर्वोक्तः एव अर्थः ग्राह्यः स्यात् तदा एतेषां चतुर्णाम् अपि धातूनाम् एकत्रैव पाठः कृतः स्यात्। वेप्री केप्री गेप्री ग्लेप्री कंपने इत्येवं पाठेन सिद्धे अस्य पृथक् पाठः किमर्थः? उत्तरस्यापि अर्थस्य ग्रहणार्थः। चात् कंपने गतौ च सूत्र विभागात् योग विभागात् इति स्वामी स्वामी यः आचार्यः सः वदति योग विभागात् वेप्री इति पृथक् केप्री इत्यादीनां पृथक् यद्ग्रहणं तस्मात् कारणात् च शब्देन पूर्वपरयोः उभयोः अर्थयोः ग्रहणं भवति। मैत्रेयस्तु चकार मंत्रेण पठित्वा आचार्यः मैत्रेयः चकारं विनैव पपाठ केप्री गेप्री ग्लेप्री एतावन् मात्रम्। तर्हि कंपने इत्यपेक्षते इत्याह अर्थनिर्देशाभावात् पूर्वोक्तः यः अर्थः वर्तते कंपने इति तस्य अध्याहारं स्वीकरोति। तन्मते कंपने इत्येव अर्थः। ग्लेपेः अर्थभेदात् पुनः पाठः। ग्लेप धातोः ग्लेप्री दैन्ये इति पूर्वमपि पाठः अस्ति। पुनः अत्र ग्लेप्री च इति पाठः अस्ति। अर्थभेदात् उभयत्र पाठः अस्ति।
पूर्वम दैन्ये अर्थे अपरत्र कंपने अर्थे गतौ अर्थे च। अग्रे रूपाणि वक्तव्यानि केप धातोः लटि केपते लिटि चिकेपे लुटि केपिता लृटि केपिष्यते लोटि केपतां लङि अकेपता विधिलिङि केपेत आशीर्लिङि केपिशिष्ट लुङि अकेपिष्ट लृङि अकेपिष्यत। एवं गेप धातो लटि गेपते लिटि जिगेपे लुटि गेपिता लृटि गेपिष्यते लोटि गेपतां लङि अगेपता विधिलिङि गेपेत आशीर्लिङि गेपिशिष्ट लुङि अगेपिष्ट लृङि अगेपिष्यत। लेप धातोस्तु रूपाणि उक्तानि एव पूर्वमेव। अग्रे मेप्रि रेप्रि लेप्रि गतौ त्रयः धातवः गत्यर्थकाः सन्ति त्रयोपि ऋजितः सन्ति। ऋजित्वस्य फलं बारंबारं पूर्वमेव उक्तं। नागलोपि शाश्वृदिताम् इति चङ्परेणौ परतः णौ परे चंग परता निच पर के णौ परे चंग परता किं भवति णौ चंग उपधाया ह्रस्वः इति सूत्रेण प्राप्तस्य उपधा ह्रस्वस्य निषेधो भवति। चंग परे णौ परता णौ परे चंग नहीं चंग परे णौ चंग परः भवति धात्वयव अणिः पूर्वः भवति धातोः परः चंग एतेषां रूपाणि वक्तव्यानि मेप धातोः लटि मेपते लिटि मिमेपे लुटि मेपिता लृटि मेपिष्यते लोटि मेपतां लङि अमेपता विधिलिङि मेपेत आशीर्लिङि मेपिशिष्ट लुङि अमेपिष्ट लृङि अमेपिष्यत। रेप धातोः लटि रेपते लिटि रिरेपे लुटि रेपिता लृटि रेपिष्यते लोटि रेपतां लङि अरेपत विधिलिङि रेपेत आशीर्लिङि रेपिशिष्ट लुङि अरेपिष्ट लृङि अरेपिष्यत। एवमेव लेप धातोः लटि लेपते लिटि लिलेपे लुटि लेपिता लृटि लेपिष्यते लोटि लेपतां लङि अलेपत विधिलिङि लेपेत आशीर्लिङि लेपिशिष्ट लुङि अलेपिष्ट लृङि अलेपिष्यत। त्रपूष लज्जाया अत्र धातौ षकारस्य इत्संज्ञा उकारस्य च इत्संज्ञा। षकारस्य तु हलन्त्यम् इत्यनेन उकारस्य उपदेशे जनुनासिक इत्यनेन द्वयोः इत्संज्ञा वर्तते। उकारस्य इत्संज्ञा अस्ति अतः अयं धातुः उदित भवति उदित्वात् इड् विकल्पो भवति स्वरति सूति सूयति भूयूदितो वा अनेन सूत्रेण स्वरति श्री धातोः सूति आदादिक सुधातोः सूयति दैवादिक सुधातोः धूय धातोः उदितां च धातूनां वलादेः आर्धातुकस्य इडागमो भवति विकल्पेन। अस्य धातोः रूपाणि लटि
त्रपते त्रपेते त्रपन्ते त्रपसे त्रपेथे त्रपध्वे त्रपे त्रपावहे त्रपामहे। प्रयोग बाहुल्यात् अस्य रूपाणि सर्वाणि उच्यन्ते। लिटि किं भवति? त्रप धातोः लिटि लकारे लिटः स्थाने प्रथम पुरुषैकवचने आत्मनेपदे तादेशे तस्य स्थाने लिटस्तजयोरेशिरेच इति एषादेशे अनुबंधलोपे त्रप ए धातोर द्वित्वे त्रप त्रप ए पूर्वस्य अभ्यास संज्ञायां तत्र हलादिशेषे त त्रप ए अस्याम अवस्थायां एत्वाभ्यास लोप विधानार्थं सूत्रमस्ति। श्री फल भजत त्रपश्च। अनेन सूत्रेण एत्वाभ्यास लोपो विधीयते। पूर्वं यत् सूत्रमुक्तम् अस्ति एत्वाभ्यास लोप विधानार्थं, तेन सूत्रेण तु अत्र एत्वाभ्यास लोपो न सिद्ध्यतः। यतोहि अतः एक हल मध्ये आदेशादेर लिटि इति सूत्रे एक हल मध्ये इति उक्तम्। एक हल मध्ये इत्यस्य अर्थः कः? असंयुक्त हल मध्यस्थस्य अकारस्य एत्वं भवति। धातुः अस्ति त्रप्, तत्र तकार र वर्णयोः संयोगः वर्तते। अतः तर इति संयोगात् परः पकारात् पूर्वः यः अकारः मध्ये यः अकारः स असंयुक्त हल मध्यस्थो नास्ति। असंयुक्त हल मध्यस्थत्वाभावात् अतः एक हल मध्ये आदेशादिर् लिटि इति सूत्रेण एत्वाभ्यास लोपयोः अप्राप्तयोः अनेन सूत्रेण विधीयते एत्वाभ्यास लोपौ। केषां भवति एत्वाभ्यास लोपः? तत्रिडि दीर्घ ऋडिकारान्तः धातुरयं वर्तते। ऋ प्लवन तरणयोः। प्लवने अर्थे तरणे च अर्थे भवति अयं धातुः तरति। लिटि ततार तेरतुः तेरुः। तत्र धातोः ऋडिकारस्य किति प्रत्यये परेपि अतुषादिषु परेषु अपि किङिति च इति प्राप्तं गुणनिषेधं बाधित्वा ऋडिच्छत्रिताम् इति सूत्रेण गुणो भवति। ऋडिकारस्य गुणः रपरः अर आदेशो भवति। त द्वित्वादिषु कार्येषु जातेषु त तर अतुस् इति रूपं भवति। अत्रापि अतः एक हल मध्ये आदेशादेर् लिटि इति सूत्रेण प्राप्तौ यौ एत्वाभ्यास लोपौ। अत्र तु असंयुक्त हल मध्यस्थः अकारः वर्तते, किन्तु तस्य एत्वाभ्यास लोप विधानस्य निषेधः अस्ति। येन सूत्रेण न शस दद वादि गुणानां गुण शब्देन भावितः यः अकारः तस्य अकारस्य हेत्वं न भवति। अत्र गुण शब्देन भावितः अकारः वर्तते। अस्मात् कारणात् न शश दद वादि गुणानाम् इति सूत्रेण हेत्वाभ्यास लोपयोः निषेधे प्राप्ते तम निषेधं बाधित्वा अनेन सूत्रेण हेत्वाभ्यास लोपौ विधीयते। तेन तेरतुः तेरुः इति रूपं भवति। फल धातुः भज धातुः यः अस्ति अत्र उभयोरपि धातुओः असंयुक्त हल मध्यस्थः अकारः वर्तते। फल फल निष्पत्तौ धातुः फलति। अकारः असंयुक्तः लकारः अपि असंयुक्तः तयोर्मध्ये अकारः अस्ति। एवमेव भज धातौ अपि भज सेवायां भकारः असंयुक्तः जकारः असंयुक्तः तयोर्मध्ये अकारः वर्तते। अकारः यद्यपि
असंयुक्त हल मध्यस्थो वर्तते तथापि अतः एक हल मध्ये आदेशादिर लिटि इति सूत्रेण हेत्वाभ्यास लोपौ प्राप्तौ न भवतः। किमर्थं न भवतः? यतो हि अत्र लण निमित्तादेशादिकं भवति। अभ्यासस्य किं भवति? अभ्यासे चर्चा इति चर्त्वं फकारस्य पकारः तेन वैरूप्यम् आयाति। भज धातौ भकारस्य जस्त्वं बकारः तेन वैरूप्यम् आयाति। तो वैरूप्य संपादकः लृण निमित्तकः आदेशः अत्र भवति आदेः। अतः एक हल मध्ये इति सूत्रेण हेत्वाभ्यास लोपयोः प्राप्तिर् नास्ति। तदर्थम अत्र सूत्रे तयोर्ग्रहणं कृतम्। फल भज अत्राप इति विषये तु उक्तमेव। अत्र असंयुक्त हल मध्यस्थः अकारो नास्ति। तर वर्णयोः संयोगात् तदर्थम एतेषां चतुर्णां धातूनां हेत्वाभ्यास लोपो विधीयते अनेन सूत्रेण। सूत्रस्य अर्थः कः? अर्थकरणार्थम अनुवृत्तिः कर्तव्या। अतः एक हल मध्ये नादेशादिर् लिटि इति सूत्रात् अतः इति अनुवर्तनीयम्, लिटि इति अनुवर्तनीयम्, हलि च सेटि इति संपूर्णं सूत्रम् अनुवर्तनीयम्। एत् कस्मात् सूत्रात् आयाति तत्रैव उक्तम्। अतः एक हल मध्ये इति सूत्र व्याख्याने उक्तम् एत् अभ्यास लोपश्च एतौ अनुवर्त्यते कस्मात्? वसोरेद्धावभ्यास लोपश्च वसोः एत् इति एत् पदम् अनुवर्तनीयम्। अभ्यास लोपश्च इमे पदे अनुवर्तनीये। किति कुतः आगच्छति? किति गमहन जनकन घसां लोपः किङ्क्यनङि इति सूत्रात् एकदेशानुवृत्त्या इति अनुवर्त्यते। अतः तथैव अस्यापि सूत्रस्य अर्थो भवति यथा अतः एक हल मध्ये इत्यस्य खलि च सेटि इत्यस्य च अर्थः अस्ति येषां त्रिफल भजत्रपां धातूनाम् अतः एकारः स्यात्। अकारस्य धात्ववयवस्य अकारस्य एकार आदेशो भवति। अभ्यास लोपश्च अभ्यासस्य लोपश्च भवति। किति लिटि कित्यो लिट् तस्मिन् परतः सेटि थलि च सेटि इत्यनुवृत्त्या सेटि थलि परे अपि हेत्वाभ्यास लोपौ भवतः। अतः त्रेपे इति रूपं भवति। त्रप ए अत्र त्रिफल भजत्रपश्च इति सूत्रेण त्रप धातोः अकारस्य एकारः आदेशो भवति। अभ्यासे यः त शब्दः तस्य लोपो भवति। एवं च त्रेप इति रूपं जायते। तत्र प्रत्यय योगे त्रेपे त्रेपाते त्रेपिरे त्रेपिषे त्रेपाथे त्रेपिद्वे त्रेपे त्रेपिबहे त्रेपिमहे। किंच बलाद्यार्धातुकाः ये प्रत्ययाः सन्ति से द्वे वहे महे एतेषां चतुर्णां इडागमः विकल्पेन भवति। अर्धधातुकस्य बलादेः इति प्राप्तं नित्यम् इडागमं बाधित्वा स्वरति सूति सूयति धूयूदितो वा इति सूत्रेण इड् विकल्पे रूपद्वयं भवति। मध्यम पुरुषैक वचने इट् पक्षे त्रेपिषे इडभावे त्रेप्से। मध्यम पुरुष बहुवचने इडागमे त्रेपिद्वे इडागमा भावे त्रेप्द्वे पकारस्य जस्त्वं बकार। उत्तम पुरुष द्विवचने बहुवचने च इडागम पक्षे त्रेपि वहे त्रेपि महे इडागमा भावे त्रेप वहे त्रेप महे इति रूपाणि भवन्ति।
अग्रे यत्र यत्र इडागम प्रसंगः तत्र तत्र इडागम विकल्पेन रूपद्वयम् यथा लुटि लकारे इडागम पक्षे त्रपिता त्रपितारौ त्रपितारः त्रपितासे त्रपितासाते त्रपिताद्वे त्रपिताहे त्रपितास्वहे त्रपितास्महे। इडागमा भावे त्रप्ता त्रप्तारौ त्रप्तारः त्रप्तासे त्रप्तासाते त्रप्ताद्वे त्रप्ताहे त्रप्तास्वहे त्रप्तास्महे। तदेव लिखितमपि लिटि त्रेपे त्रेपाते इति रूप त्रेपिरे इति रूपाणि उक्तानि उदित्वात् इड्वा धातु उदित अस्ति तस्मात् कारणात् इडागमः विकल्पेन भवति त्रपिता त्रप्ता इति रूपद्वयं दत्तम्। एवमेव लिटि इडागम पक्षे त्रपिष्यते त्रपिष्येते त्रपिष्यन्ते त्रपिष्यसे त्रपिष्येते त्रपिष्यद्वे त्रपिष्ये त्रपिष्यावहे त्रपिष्यामहे। इडागमा भावे त्रप्स्यते त्रप्स्येते त्रप्स्यन्ते त्रप्स्यसे त्रप्स्येते त्रप्स्यद्वे त्रप्स्ये त्रप्स्यावहे त्रप्स्यामहे। लोटि त्रपतां त्रपेतां त्रपन्तां त्रपस्व त्रपेतां त्रपध्वं त्रपै त्रपावहै त्रपामहै। लङि अत्रपत अत्रपेतां अत्रपन्त अत्रपथाः अत्रपेतां अत्रपध्वं अत्रपे अत्रपावहि अत्रपामहि। विधिलिङि त्रपेत त्रपेयातां त्रपेरन् त्रपेथाः त्रपेयाथां त्रपेध्वं त्रपेय त्रपेवहि त्रपेमहि। आशीर्लिङि रूपद्वयम् इडागमे त्रपिशिष्ट त्रपिशीयास्तां त्रपिशीरन् त्रपिशीष्ठाः त्रपिशीयास्तां त्रपिशीध्वं त्रपिशीय त्रपिशीवहि त्रपिशीमहि। इडागमा भावे रूपं लिखितम् अपि त्रपिशिष्ट त्रप्सिष्ट त्रप्सिष्ट त्रप्सीयास्तां त्रप्सीरन् त्रप्सिष्ठाः त्रप्सीयास्तां त्रप्सीध्वं त्रप्सीय त्रप्सीवहि त्रप्सीमहि। लुङि इडागम पक्षे अत्रपिष्ट अत्रपिशाताम् अत्रपिशत अत्रपिष्ठाः अत्रपिशाताम् अत्रपिध्वम् अत्रपिड्ध्वम् अत्रपिषि अत्रपिष्वहि अत्रपिष्महि। इडागमा भावे अत्रप्त जलो जले इति सकार लोप अत्रप्त अत्रप्साताम् अत्रप्सत अत्रप्थाः अत्रप्साताम् अत्रप्ध्वम् अत्रप्सि अत्रप्स्वहि अत्रप्स्महि। लिङि इडागमे अत्रपिष्यत अत्रपिष्येताम् अत्रपिष्यन्त अत्रपिष्यथाः अत्रपिष्येताम् अत्रपिष्यध्वम् अत्रपिष्ये अत्रपिष्यावहि अत्रपिष्यामहि। इडागमा भावे अत्रप्स्यत अत्रप्स्येताम् अत्रप्स्यन्त अत्रप्स्यथाः अत्रप्स्येताम् अत्रप्स्यध्वम् अत्रप्स्ये अत्रप्स्यावहि अत्रप्स्यामहि। अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।